ॐ पूर्वोक्तेवं गुणविशेषणविशिष्टायां शुभतिथौ सुपर्णसगोत्रोद्भवस्य मातृश्री जयप्रदानाम्न्याः पुत्रः टेकि श्रीकान्त नामधेयस्यास्य धर्मपत्नी मौनिका नाम्न्याः अनयोर्दम्पत्योः पुत्रिका वेदश्रीनाम्न्याः विशेषतः टेकि श्रीकान्त नामधेयस्य जन्मदिनसन्दर्भे वेदाशीर्वचनम्। वर्धयैनमेनं वर्धय वर्धयैनं महदे महदयैनं वर्धय वर्धयैनं महदे एनं महदे महदयैनमेनं महदे सौभगाय सौभगाय महदयैनमेनं महदे सौभगाय महदे सौभगाय सौभगाय महदे महदे सौभगाय विश्वे विश्वे सौभगाय महदे महदे सौभगाय विश्वे सौभगाय विश्वे विश्वे सौभगाय सौभगाय विश्वएनमेनं विश्वे सौभगाय सौभगाय विश्वएनं विश्वएनमेनं विश्वे विश्वएनमन्वन्वेनं विश्वे विश्वएनमनो येनमन्वन्वेनमेनमनुवदन्तु वदन्त्वन्वेनमेनमनुवदन्तु अनुवदन्तु वदन्त्वन्मनुवदन्तु देवा देवा वदन्त्वन्मनुवदन्तु देवाः वदन्तु देवा देवा वदन्तु वदन्तु देवाः देवा।